विश्वभुग् विभुः सत्कर्ता सत्कृतः
ते सिष्टसिष्टेष्टः शिखण्डी नाहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रार्थितः प्राणः प्राणदो वासवानुजः अपाग्ने धीरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दाधरो धूर्ज्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरसौरीर्जनेश्वरः अनुकूलः सतावर्तः पद्मपद्मनिरीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः सामयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परद्भिः परमस्पष्टस्तुष्टः पुष्टः सुभिक्षणः रामो वीरामो वीरातो मार्गो नेयो नयो नयः वीरः शक्तिमतं श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्राणवः पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तवायुरघोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विर्णः स्थविष्ठो भूर्धर्मजुहो महामखः नक्षत्रेक्ष्यमः क्षामः समीहनः यज्ञयज्ञो महेज्यश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् शुभ्रतः सुमुखः सुक्ष्मः सुघोषः सुखदः सुहृत् मनोहारोजितक्रोधो वीरबाहुर्विदारणः श्वावनः शोभशो व्यापी नैकत्मा नैककर्मकृत् वश्चरो वश्चलो वश्चिरत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्करमक्षरम् अभिज्ञाता सहस्रांशुर्विधता कृतलक्षणः गहस्तिनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देविशो देवभृद्गुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतकृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतकः सोमः पूरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दासार्हा सत्त्वदम्पतिः जीवो वीरायिता साक्षी मुकुन्दो मीतविक्रमः अम्भुनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महर्हः स्वाभाव्यो जीतमित्रः प्रमोदनः
शोभ्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रधो दुम्बरो शुद्धश्चाणुरन्ध्रा निशोधनः सहस्रार्चे सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तेरानहो चित्यो भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूला
विधृतानि महात्मनः ससुरासुरगन्धर्वं सयाक्षोरगराक्षसं जगद्वाशे वर्तते इदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृति युधिष्ठिर संवादे श्री विष्णुर्दिव्य सहस्रनाम।